श्री महिषासुरमर्दिनी अष्टोत्तरशतनामावली। ॐ महत्यै नमः। ॐ चेतनायै नमः। ॐ मायायै नमः। ॐ महागौर्यै नमः। ॐ महेश्वर्यै नमः। ॐ महोदरायै नमः। ॐ महाबुद्ध्ये नमः। ॐ महाकाल्यै नमः। ॐ महाबलायै नमः। ॐ महासुधायै नमः। ॐ महानिद्रायै नमः। ॐ महामुद्रायै नमः। ॐ महोदयायै नमः। ॐ महालक्ष्म्यै नमः। ॐ महाभोग्यायै नमः। ॐ महामोहायै नमः। ॐ महाजयायै नमः। ॐ महातुष्ट्ये नमः। ॐ महालग्नायै नमः। ॐ महाधृत्यै नमः। ॐ महाघोरायै नमः। ॐ महादंष्ट्रायै नमः। ॐ महाकान्त्यै नमः। ॐ महास्मृत्यै नमः। ॐ महापद्मायै नमः। ॐ महामेधायै नमः। ॐ महाभोदायै नमः। ॐ महातपसे नमः। ॐ महास्थानायै नमः। ॐ महारावायै नमः। ॐ महारोषायै नमः। ॐ महायुधायै नमः। ॐ महाबन्धसंहर्त्यै नमः। ॐ महाभयविनाशिन्यै नमः। ॐ महानेत्रायै नमः। ॐ महावक्त्रायै नमः। ॐ महावक्षसे नमः। ॐ महाभुजायै नमः। ॐ महामहीरुहायै नमः। ॐ पूर्णायै नमः। ॐ महाछायायै नमः। ॐ महानघायै नमः। ॐ महाशान्त्यै नमः। ॐ महाश्वासायै नमः। ॐ महापर्वतनन्दिन्यै नमः। ॐ महाब्रह्ममयै नमः। ॐ मात्रे नमः। ॐ महासारायै नमः। ॐ महासुरज्ञै नमः। ॐ महत्यै नमः। ॐ पार्वत्यै नमः। ॐ चर्चितायै नमः। ॐ शिवायै नमः। ॐ महाक्षान्त्यै नमः। ॐ महाभ्रान्त्यै नमः। ॐ महामन्त्रायै नमः। ॐ महामाकृत्यै नमः। ॐ महाकुलायै नमः। ॐ महालोलायै नमः। ॐ महामायायै नमः। ॐ महाफलायै नमः। ॐ महानीलायै नमः। ॐ महाशीलायै नमः। ॐ महाबलायै नमः। ॐ महाकलायै नमः। ॐ महाचित्रायै नमः। ॐ महासीतवे नमः। ॐ महाहेतवे नमः। ॐ यशस्विन्यै नमः। ॐ महाविद्यायै नमः। ॐ महास्त्यायै नमः। ॐ महागत्यै नमः। ॐ महासुखिन्यै नमः। ॐ महादुःस्वप्ननाशिन्यै नमः। ॐ महामोक्षकप्रदायै नमः। ॐ महापक्षायै नमः। ॐ महायशस्विन्यै नमः। ॐ महाभद्रायै नमः। ॐ महावाण्यै नमः। ॐ महारोगविनाशिन्यै नमः। ॐ महाधारायै नमः। ॐ महाकारायै नमः। ॐ महामार्त्यै नमः। ॐ खेचर्यै नमः। ॐ महाक्षेमङ्कर्यै नमः। ॐ महाक्षमायै नमः। ॐ महैश्वर्यप्रदायिन्यै नमः। ॐ महाविषघ्न्यै नमः। ॐ विषदायै नमः। ॐ महाद्रग्विनाशिन्यै नमः। ॐ महावर्षायै नमः। ॐ महातत्त्वायै नमः। ॐ महाकैलासवासिन्यै नमः। ॐ महासुभद्रायै नमः। ॐ सुभगायै नमः। ॐ महाविद्यायै नमः। ॐ महासत्यै नमः। ॐ महाप्रत्यङ्गिरायै नमः। ॐ महानित्यायै नमः। ॐ महाप्रलयकारिण्यै नमः। ॐ महाशक्त्यै नमः। ॐ महामत्यै नमः। ॐ महामङ्गलकारिण्यै नमः। ॐ महादेव्यै नमः। ॐ महालक्ष्म्यै नमः। ॐ महामात्रे नमः। ॐ महापुत्रायै नमः। ॐ महासुरविमर्दिन्यै नमः।